गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मूलाधारे वारिजपत्रे सुचतुष्के वं शं शं सं वर्णविशाले सुविशाले रक्तं वर्णं श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। ॐ मूलाधारे वारिजपत्रे सुचतुष्के वं शं शं सं वर्णविशाले सुविशाले रक्तं वर्णं श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। स्वादिष्ठाने षड्जलपत्रे सतुलिके बालान्तावा वर्णविशाले सुविशाले पीतं वर्णं वाक्पतिरूपं द्रुहिणन्तं नाभौ पद्मौ पत्रदसारे डफवर्णे लक्ष्मीकान्तं गरुडारूढं नरवीरं नीलं वर्णं निर्गुणरूपं निगमान्तं हृत्पादान्ते द्वादशपत्रे कटवर्णे साम्बं शैवं हंसविशेषं समयन्तं सर्गस्थितन्यं कुर्वन्तं शिवशक्तिं कण्ठस्थाने चक्रविशुद्धे कमलान्ते चन्द्राकारे षोडशपत्रे स्वरवर्णे मायाधीशं बीजं शिवं तं निजरूपं आज्ञाचक्रे भ्रुकुटिस्थाने द्विदलान्ते हंसं बीजं ज्ञानसमुद्रं गुरुमूर्तिं विद्युद्वर्णं ज्ञानमयन्तं जटिलाख्यं मूर्तिस्थाने वारिदपत्रे शशिबीजे शुभ्रं वर्णं सह पद्मसहस्रं सुविशालं हंबीजाख्यं वर्णसहस्रं तुर्यान्तं ब्रह्मानन्दं ब्रह्ममुकुन्दं भगवन्तं ब्रह्मज्ञानं सत्यमनन्तं भवरूपं पूर्णं चिद्गणपद्यमखण्डं शिवरूपं शान्ताकारं शेषशयानं सुरवन्द्यं कान्तानादं कोमलगात्रं कमलाक्षं चिन्तारत्नं चिद्गणपूर्णं जिजराजं मूलाधारे वारिजपत्रे सुचतुष्के वां शं शं सं वर्णविशाले सुविशाले रक्तं वर्णं श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। ॐ श्रीपतञ्जलये नमः। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीपतञ्जलये नमः। ॐ श्री दत्तात्रेयाय नमः। ఓం శ్రీ మా పితృసమానులైన అరుళనిధి శ్రీ కిషోర్ గురువు గారికి వారి పాదపద్మాలకు నా నమస్కారములు. ఈరోజు పారాయణ పూర్తి. నమస్కారం అండి గురువుగారు.